चूर्णयामास महता भारेण कनकाचलः तास्तथा भग्नमनसो भग्नबाहुरुकन्धरान् विज्ञाय भगवांस्तत्र बभूव गरुडध्वज गिरिपात विनिस्पिष्टान् विलोक्यामरदान्यवान् ईक्षया जीवयामास निर्जरान् निर्वणान्यथा गिरिं चारोप्य गरुडे हस्तैनैकेन लीलया आरुह्य प्रयया बब्धिं सुरासुरगणैर्वृतः अवरोप्य गिरिं स्कन्धात् सुपर्णः पतताम्बरः ययो जलान्त उत्सृज्य हरिणा स विवर्जितः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे अमृतमथने मन्दराचलानयनं नाम षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः। श्रीशुक उवाच ते नागराजमान्मन्त्र्या फलभागेन वाशुके परिवीय गिरौ तस्मिन् नेत्रमब्धिं मुदान्विताः आरेभिरे सुसंयत्ता अमृतार्थं कुरुद्वः हरिः पुरस्ताज्जगृहे पूर्वं देवास्ततोऽभवन् तन्नैच्छन्देत्यपतयो महापुरसचेष्टित न गृह्णीमो वयं पुच्छम् अहेरङ्गममङ्गलम् स्वाध्यायश्रुतसम्पन्नाः प्रख्याता जन्मकर्मभिः इति तूष्णीं स्थिताद्दैत्यान् विलोक्य पुरुषोत्तमः स्मयमानो विसृज्याग्रं पुच्छं जग्राह सामरः कृतस्थानविभागास्त एवं कश्यपनन्दनाः मन्मन्थो परमायत्ता अमृतार्थं पयोनिधिं मध्यमानेर्णवे सोद्रे रनाधारो ह्यपोविशत् ध्रियमाणोऽपि बलिभिर्घोरवात् पाण्डुनन्दन ते सुनिर्वृण्णमनसः परिम्लानमुखश्रियः आसन् स्वपौरुषे नष्टे दैवेनादिबलीयसा विलोक्य विघ्नेशविधं तदेश्वरो दुरन्तवीर्यो वितथाभिसन्धि कृत्वा वपुः काच्छपमद्भुतं महत् प्रवेश्यतोऽयं गिरिमुज्जहार तमुत्थितं वीक्ष्य कुलाचलं पुनः समुत्थिता निर्मथितुं सुरासुराः दधार पृष्ठेन सलक्षयोजन प्रस्तारिणा द्वीप इवापरो महान् सुरासुरेन्द्रैर्भुजवीर्यवेपितं परिभ्रमन्तं गिरिमङ्गपृष्ठत बिभ्रत्तदावर्तनमादिकच्छपो मेनेऽङ्गकण्डूयनमप्रमेयः तथा सुरा नाविशदासुरेण रूपेण तेषां बलवीर्यमीरयन् उद्दीपयन् देवगणाश्च विष्णुर्दैवेन नागेन्द्रमबोधरूपः उपर्यगेन्द्रं गिरिराडिवान्य आक्रम्य हस्तेन सहस्रबाहु तस्थौ देवी ब्रह्म भवेन्द्रमुख्यैर्भिष्टो वद्भिः सुमनोभिवृष्टः उपर्यधश्चात्मनि गोत्रनेत्रयोः परिणते प्राविशता समेधिताः ममन्थुरब्धिं तरसा मदोत्कटा महादृणाक्षोभितनक्रचक्रम् अहीन्द्रसाहस्रकठोरदृङ्मुखस् वासाग्निधूमा हतवर्चसोऽसुराः पौलोककाले यबलिल्लवलादयो दावाग्निदग्धा सरला इवाभवन् देवाश्च तच्छ्वा सशिखा हतप्रभान् धूम्राम्बरस्त्रक्वरकञ्चुकाननान् समभ्यवर्षन् भगवद्वशाघना बभुः समुद्रोऽम्युपगूढवायवः मध्यमान तथा सिन्धुर्देवासुरवरूथपे यदा सुधा न जायेत निर्ममन्थाजितः स्वयं मेघश्यामः कनकपरधिः कर्णविद्योतविद्योन् मूर्ध्नि भ्राजत् विलुलितकचः श्रद्धरो रक्तनेत्रः
जैत्रेर्दोभिर्जगदभयदैर्दन्दशूकं गृहीत्वा मत्नन्मत्ना प्रतिगिरिरिवाशो भताथो धृताद्रिः निमर्थ्यमान दुदधेरभुद्विषं महोल्बणं हालहलाभमग्रतः सम्भ्रान्तमीनोन्मकरा हि कच्छपात्तिमिद्विपग्रा हतिमिलिङ्गलाकुलात् तदुग्रवेगं दिशि दिश्युपर्यधो विसर्पद्युत्सर्पदसह्यमप्रति भीतः प्रजादुद्रुवुरङ्गसेश्वरा अरक्ष्यमाणः शरणं सदाशिवं विलोक्य तं देववरं त्रिलोक्या भवाय देव्याभिमतं मुनीनाम् आसीनमद्रापवर्गहेतोस्तपोजुषाणां स्तुतिभिः प्रणेमुः प्रजापतय ऊचुः देवदेव महादेव भूतात्मन् भूतभावन त्राहि न शरणापन्नास्त्रैलोक्य दहनाद्विषात् त्वमेकः सर्वजगत ईश्वरो बन्धमोक्षयोः तं त्वामर्चन्ति कुशलाः प्रपन्नार्तिहरं गुरुं गुणमय्या स्वशक्त्यास्य सर्गस्थित्यप्ययान् विभो धत्से यदा स्वदृग्भूमन् ब्रह्म विष्णु शिवाभिधाम् त्वं ब्रह्म परमं गुह्यं सदसदभावभावनः नानाशक्तिभिराभातस्त्वमात्मा जगदीश्वरः त्वं शब्दयो निर्जगदादिरात्मा प्राणेन्द्रियद्रव्यगुणस्वभावः कालः क्रतो सत्यमृतं च धर्मस्त्व यक्षरं यत्त्रिविधामनन्ति अग्निर्मुखं ते खिलदेवतात्मा क्षितिं विदुर्लोकभवाङ्घ्रिपङ्कजम् कालं गतिं ते खिलदेवतात्मनो दिशश्च कर्णो रसनं जलेशम् नाभिर्नभस्ते श्वसनं नभस्वान् सूर्यश्च चक्षुंसि जलं स्मरेतः परावरात्मा श्रयणं तवात्मा सोमो मनोद्योर्भगवञ्चिरस्ते कुक्षे समुद्रा गिरयो स्थितसङ्गा रोमाणि सर्वौषधिविरुधस्ते छन्दांसि साक्षात् तव सप्तधातवस्त्रिया मयात्मन् हृदयं सर्वधर्मः मुखानि पञ्चोपनिषदस्तवेष यस्त्रिंशदष्टोत्तरमन्त्रवर्गः यत्तच्छिवाख्यं परमार्थतत्त्वं देवस्वयं ज्योतिरवस्थितिस्ते छाया स्वधर्मोर्मिषुयर्विसर्गो नेत्रत्रयं सत्त्वरजस्तमांसि साङ्ख्यात्मना शास्त्रकृतस्तवेक्षा छन्दोमयो देवऋषिः पुराणः न ते गिरित्राखिललोकपाल विरिञ्च वैकुण्ठसुरेन्द्रगम्यं ज्योतिः परं यत्र रजस्तमश्च सत्त्वं न यद्ब्रह्मनिरस्तभेदं कामध्वरत्रिपुरकालगराद्यनेक भूतद्रुह क्षपयतः श्रुतयेन तत्ते यस्त्वन्तकाल इदमात्मकृतं स्वनेत्र वह्निस्फुलिङ्गशिखया भसितं न वेद ये त्वात्मरामगुरुभिर्हृदि चिन्तिताङ्घ्रे द्वन्द्वं चरन्तमुमया तपसाभितप्तं कथन्त उग्रपरुषं निरतं श्मशाने तेनूनभूतमविदंस्तव हाद्दलज्जा तत्तस्य ते सदसतो परतः परस्य नाञ्जः स्वरूपगमने प्रभवन्ति भूम्नः ब्रह्मादयः किमुत संस्तवने वयं तु तत्सर्गसर्गविषया अपि शक्तिमात्रम् एतत्परं प्रपश्यामो न परं ते महेश्वर मृडनाय हि लोकस्य व्यक्तिस्थे व्यक्तकर्मणः श्रीशुक उवाच
तद्वीक्ष्य व्यसनं तासां कृपयाभिषपीडितः सर्वभूतसुहृद्देव इदमाह सतीं प्रियाम् शिव उवाच अहो बत भवान्येतत् प्रजानां पश्य वैशसां क्षीरोदमथनोद्भूतात् कालकूटादुपस्थित आशां प्राणपरिप्स्नूनां विधेयमभयं हि मे एतावान्नि प्रभोरर्थो यददीनपरिपालनम् प्राणैः स्वे प्राणिनः पान्ते साधवक्षणभङ्गुरेः बद्ध्वैरेषु भूतेषु मोहितेष्वात्ममायया पुंसः कृपयतो भद्रे सर्वात्मा प्रीयते हरिः प्रीते हरो भगवते प्रिये हंसचराचरः तस्मादिदं गरं भुञ्जे प्रजानां स्वस्तिरस्तु मे श्रीशुक उवाच एवमामन्त्र्य भगवान् भवानीं विश्वभावनः तद्विषं जग्धुमारेभे प्रभवज्ञान्वमोदत ततः करतलीकृत्य व्यापिहालाहलं विषम् अभक्षयन् महादेवः कृपया भूतभावनः तस्यापि दर्शयामास स्ववीर्यं जलकल्मषः यच्चकार गले नीलं तच्च साधुर्विभूषण तप्यन्ते लोकतापेन साधवः प्रायसो जनाः परमाराधनं दद्धे पुरुषस्याखिलात्मनः निशम्य कर्म तच्छम्भोर्देवदेवस्य मीढुषः प्रजा दाक्षायणी ब्रह्मा वैकुण्ठश्च शशंसिरे प्रस्कन्नं पिबतः प्राणेर्यत्किञ्चिज्जगृहुस्मतत् वृश्चिका हि विशोषध्यो दन्दशूकाश्च ये परे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टस्कन्धे अमृतमथने सप्तमोऽध्यायः अथाष्टमोऽध्यायः श्रीशुक उवाच पीते गरे विशाङ्केण क्रीतास्ते मरदानवाः ममन्थुस्तरसा सिन्धुं हविर्धानि ततो भवत् तामग्निहोत्रिमिषयो जग्र्हुर्ब्रह्मवादिनः यज्ञस्य देवयानस्य मेध्याय हविषे नृप ततः उच्चैश्रवः नाम हयो भुच्चन्द्रपाण्डुरः तस्मिन् बले स्पृहां चक्रे नेन्द्रे ईश्वर शिक्षया तत् ऐरावतो नाम वारुणेन्द्रो विनिर्गतः दन्तैश्चतुर्भिः श्वेतादेर्हरन् भगवतो महीम् कौस्तुभाख्यमभूद्रत्नं पद्मरागो महोदधे तस्मिन् हरे स्पृहां चक्रे वक्षोऽलङ्करणे मणौ ततो भवत्पारिजातः सुरलोकविभूषण पुरयत्यर्थिनो योऽर्थः शश्वद्भुवि यथा भवान् ततश्चाप्सरसो जाता निष्ककण्ठ्यस्तु वाससः रमण्यः स्वर्गिणां वल्गोक्तिलीलावलोकने ततश्चाविर्भूत् साक्षात् श्रीरमा भगवत्परा रजयन्ते दिशः कान्त्या विद्युत्सौदामनि यथा तस्यां चक्रुः स्त्रिहां सर्वे ससुरासुरमानवाः रूपोदार्यवयो वर्ण महिमा क्षिप्तचेतसः तस्या आसनमानिन्ये महेन्द्रो महद्भुत मूर्तिमत्यः सरिच्छ्रेष्ठा हेमकुम्भिर्जलं शुचिः अभिषेचनिका भूमिराहरत् सकलौषधिः गावः पञ्च पवित्राणि वसन्तो मधुमाधवौ ऋषयः कल्पयाञ्चक्रुरभिषेकं यथाविधि जगुर्भद्राणि गन्धर्वा नट्यश्च न नितुर्जुगः मेघा मृदङ्गपणवम् ऊर्जानकगोमुखान् व्यनादयन् शङ्खवेणो वीणास्तु मुलनिस्वनान् ततोऽभिशिशिचुर्देवीं श्रियं पद्मकरां सतीं दिगिभापूर्णकलशे सूक्तवाक्यैर्द्विजेरितेः समुद्रः पीतकोशेय वाससी समुपाहरत् वरुणस्रजं वैजयन्ते मधुना मत्तषट्पदाम्
भूषणानि विचित्राणि विश्वकर्मा प्रजापतिः हारं सरस्वती पद्मम् अजो नागाश्च कुण्डले ततः कृतस्त्वय्यनोत्पलस्त्रजं न दद्विरेफां परिगृह्य पाणिना चचालवक्त्रं सुकुपोलकुण्डलं सव्रीडहासं ददति शुशोभनम् स्तनद्वयं चातिकृशोदरी समं निरन्तरं चन्दनकुङ्कुमोक्षितम् ततस्ततो नु पुरवल्गुषिञ्जितेर्विसर्पते हेमलते वसा बभो विलोकयन्ति निरवद्यमात्मनः पदं ध्रुवं चाप्यभिचारि सद्गुणम् गन्धर्वयक्षासुरसिद्धचारण त्रैविष्टपेयादिसुनान् विवन्दत् नूनं तपो यस्य न मन्युनिर्जयो ज्ञानं क्वचित्तच्च न सङ्गवर्जितम् कश्चिन्महास्तस्य न कामनिर्जयः स ईश्वरः किं परतो व्यपाश्रयः धर्मः क्वचित् तत्र न भूतसौहृदम् त्यागः क्वचित् तत्र न मुक्तिकारणम् वीर्यं न पुंसोत्यजवेगनिष्कृतम् न हि द्वितीयो गुणसङ्गवर्जितः क्वचित् चिरायुर्न हि शीलमङ्गलम् क्वचित् तदप्यस्ति न वेद्यमायुषः यत्रो भयं कुत्र च सोऽप्यमङ्गलः सुमङ्गलः कश्चन काङ्क्षते हि माम् एवं विमर्श्या व्यभिचारि सद्गुणैर्वरं निजेकाश्रयता गुणाश्रयम् वप्रे वरं सर्वगुणैरपेक्षितं रमामुकुन्दं निरपेक्षमीप्सितम् तस्यां सदेश उशतीं नवकञ्जमालां माद्यन्मधुव्रतवरूथ गिरोपघुष्टाम् तस्थो निधाय निकटे तदुरस्वधाम सव्रीडहास विकसन्नयनेन यात तस्या स्त्रियस्त्रिजगतो जनको जनन्या वक्षो निवासमकरोत परमं विभूते श्रीः स्वाहा प्रजाः चकुरेण निरीक्षणेन यत्र स्थिते धयत साधपतिं त्रिलोकान् शङ्खतूर्यमृदङ्गानां वादित्राणां पृथुस्वनः देवानुगानां शस्त्रीणां नृत्यतां गायतामभूत् ब्रह्मरुद्राङ्गिरो मुख्याः सर्वे विश्वसृजो विभो ईडिरे वितथैर्मन्त्रेस्तलिङ्गे पुष्पवर्षिणः श्रिया विलोकिता देवाः स प्रजापतयः प्रजाः शीलादिगुणसम्पन्ना लेभिरे निवृत्तिं पराम् निषत्त्वालोलुपा राजन् निरुद्योगागतत्रपाः यदा चोपेक्षिता लक्ष्म्या बभुवुर्दैत्यदानवाः अथासीद्वारुणी देवी कन्याकमललोचना असुराजगृहुस्ताम्बे हरेरनुमतेन ते अथो दधेर्मध्यमानात् काश्यपेरमृतार्थिभिः उदतिष्ठन् महाराज पुरुषः परमाद्भुतः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणस्रग्वे सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टं मणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतापूर्णकलशं बिभ्रतवलयभूषितः स वै भगवतः साक्षात् विष्णोर्रंसांशसम्भवः धनवन्तरिरिति ख्यात आयुर्वेदृगज्जभाक् तमालोक्यासुराः सर्वे कलशं चामृताभृत लिप्सन्तः सर्ववस्तूनि कलशं तरसाहरं नीयमाने सुरैतस्मिन् कलशे मृतभाजने विषण्णमनसो देवा हरिं शरणमाययुः इति तदैन्यमालोक्य भगवान् भृत्यकामकृत् मा खिद्यत्तमिथोऽर्थं वः साधयिष्ये स्वमायया मिथः कलिरभूत्तेषां
तदर्थे तर्षचेतसाम् अहं पूर्वं न त्वमिति प्रभो देवः स्वं भागमर्हन्ते ये तुल्याया सहेतवः सत्रयाग इवैतस्मिन् एष धर्मः सनातनः इति स्वाप्रत्ययसेन्ध्वन्वै दैतेया जातमत्सराः दुर्बलः प्रबलान् राजन् गृहीत कलशान्मुः एतस्मिन्नन्तरे विष्णुः सर्वोपाय विधीश्वरः योषितरूपमनिर्देश्य दधार परमाद्भुतम् प्रेक्षणीयोत्पलश्याम सर्वावयवसुन्दर समानकर्णाभरणम् सुकुपोलन्नसानन नवयौवननिवृत्तस्तनभारकृशोदर मुखामोदानुरुक्ताले झङ्कारोद्विग्नलोचन बिभ्रत्स्वकेशभारेण मालामुत्फुल्लमल्लिकाम् सुग्रीवकण्ठाभरणम् सुभुजाङ्गदभूषितम् विरजाम्बरसंवीत नितम्बद्वीपशोभया काञ्चाप्रविलसद्वल्गो चलच्चरणनूपुर सव्रीडस्मिद्विक्षिप्त भुविलासवलोकने दैत्ययूथपचेतस्सु काममुद्दीपयन्मुहुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे भगवन्मायोपलम्भनं नामाष्टमोऽध्यायः। अथ नवमोऽध्यायः। श्रीशुक उवाच तेऽन्योन्यतो सुरापात्रं हरन्त्यक्तशोहृदाः क्षिपन्तो दस्युधर्माण आयन्तिं ददृशो स्त्रिया अहो रूपमहो धाम अहो अस्या नवं वयः इति ते तामभिद्रुत्य पप्रच्छुर्जातहृच्छयाः का त्वं कञ्जपलाशाक्षे कुतो वां किञ्चिकीर्षसे कस्यासे वदवामोरो मत्नन्तीव मनांसिनः न वयं त्वामरद्येत्यः सिद्धगन्धर्वचारणे नासस्पृष्टपूर्वां जानीमो लोकैश्चकितो निभिः नूनं त्वं विधिना शुभ्रुः प्रेषितासि हरिणां सर्वेन्द्रियमनः प्रीतिं विधातुं सघृणेन किं सा त्वं न स्पर्धमानानाम् एकवस्तूनि मानिनी ज्ञातीनां बद्धवैराणां संविधस्तसुमध्यमे वयं कश्यपदायाद भ्रातरः कृतपौरुषाः विभज्यस्व यथा न्यायं नैव भेदो यथा भवेत् इत्युपमन्त्रितो दैत्यैर्मायायोषिद्वपुर्हरिः प्रहस्य रुजिरापाङ्गैत् निरीक्षन्निदमब्रवीत्। श्रीभगवानुवाच कथं कश्यपदायादः पुंश्चल्यां मयि सङ्गताः विश्वासं पण्डितो जातो कामिनीषु न यातिः सालावृकाणां स्त्रीणां च स्वैरिणां सुरद्विषः सख्यान्याहुरनित्यानि नूत्नं विचिन्वताम्। श्रीशुक उवाच इति ते क्ष्वेलितैस्तस्या आश्वतमनसोऽसुराः जहसुरभावगम्भीरं ददुश्चामृतभाजनम् ततो गृहीत्वामृतभाजनं हरिर्बभाष ईषत्स्मृतशोभया गिरा यद्यभ्युपेतं क्वच साध्वसाधु वा कृतं मया वो विभजे सुधामिमाम् इत्यभिव्याहृतं तस्या आकर्ण्यासुरपुङ्गवाः अप्रमाणविदस्तस्यास्तत्तथेत्यन्वमंशत अथो पौष्यकृता स्नाना हुत्वा च हविषानल दत्त्वा गोविप्रभूतेभ्यः कृष्णस्वत्सयनाद्विजेः यथोपजो संवाशांसे परिधाय हृतानि ते कुशेषु प्राविशन् सर्वे प्रागग्रे स्वविभूषिताः प्राङ्मुखे पूपविष्टेषु सुरेषु दितजेषु च धूपमोदितशालायां दुष्टायां माल्यदीपके तस्यां नरेन्द्रकरभोरुरुषत्तुकूल श्रोणीतटालसगतिर्मदविह्वलाक्षी
सा कूजति कनकनूपुरसिरञ्जितेन कुम्भस्तने कलशपाणिरथा विवेश तां श्रीसखीं कनककुण्डलचारुकर्णा नासाकपोलवदना परदेवताख्यम् संवीक्ष्य सम्मुमुहुर्स्मितवीक्षणेन देवासुरा विगलितस्तनपट्टिकान्ताम् असुराणां सुधादानं सर्पाणामिव दुर्नयां मत्वा जातनिशंशानां न तां व्यभजदच्युतः कल्पयित्वा पृथक् पङ्क्ते रुभयेषां जगत्पतेः तांश्चोपवेशयामास स्वेषु स्वेषु च पङ्क्तिषु दैत्यान् गृहीत कलशो वञ्चयन्नुपसञ्चरे दुरस्थानपायमास जरा मृत्युहरां सुधां ते पालयन्त समयः मसुरः स्वकृतं नृप तूष्णीमासन् कृतस्नेह स्त्रीविवादजुगुप्सया तस्यां कृताति प्रणयाः प्रणयापायकातराः बहुमानेन चाबद्धा नोचुः किञ्चन विप्रियां देवलिङ्गप्रतिच्छन्नः स्वरभानुर्देव संसदे प्रविष्टः सोममपि वा चन्द्रार्काभ्यां ससूचितः चक्रेण क्षुरधारेण जहारप्पिबतः शिरः हरिस्तस्य कबन्धस्तु सुधया प्लावितोपतत् शिरस्त्वमरतां नीतम् अजो गृहमचीक्लिपत यस्तु पर्वणि चन्द्रार्का वभिधावति वैरधिः पीतप्रायैर्मिते देवैर्भगवान् लोकभावनः पश्यतामसुरेन्द्राणां स्वं रूपं जगृहे हरिः एवं सुरासुरगणः समदेशकाल हेत्वर्थकर्म मतयोऽपि फले विकल्पाः तत्रामृतं सुरगणः फलमञ्जसा यत्पादपङ्कजरजः श्रयणान्न दैत्याः यद् युज्यते सुवसुकर्म मनोवचोभिर्देहात्मजादिषु निर्भित्तदसत्पृथक्त्वात् तैरेव सद्भवति यत् क्रियते पृथक्त्वात् सर्वस्य तद्भवति मूलनिषेचनं यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे अमृतमथने नवमोऽध्यायः। अथ दशमोऽध्यायः। श्रीशुक उवाच इति दानवदेतेया नावितन्नमृतं नृप युक्तः कर्मणि यातश्च वासुदेवपराङ्मुखाः साधयित्वामृतं राजन् पाययित्वा सकान्सुरान् पश्यतां सर्वभूतानां ययो गरुडवाहनः सपत्नानां परामृद्धे दृष्ट्वा ते दितिनन्दनाः अमृष्यमाणा उत्पेतुर्देवान् प्रत्युज्यतायुधाः ततः सुरगणः सर्वे सुधया पीतयैधिताः प्रतिसंयुयुधुः शस्त्रैर्नारायणपदाश्रयः तत्र दैवासुरो नाम रणः परमदारुणः रोधुष्य धन्वतो राजस्तुमुलो रोमहर्षणः तत्रान्योन्यं सपत्नास्ते संरब्धमनसोरणे समासाद्यासिभिर्बाणैर्निजघ्नुर्विविधायुधे शङ्खतूर्यमृदङ्गानां भेरिडमरिणां महान् हस्त्यस्वरथपत्तीनां नदतां निःस्वनोऽभवत् रथिनो रथिभिस्तत्र पत्तिभिः सह पत्तयः हयाहयैर्भिश्चाभैः समसज्जन्त संयुगे उष्ट्रैः केचिदिभैः केचित् दपरे युयुधः खरैः केचित् घोरर्मृगैर्वृक्षैर्द्वीपिभिर्हरिभिर्भटाः गृध्रैर्गङ्गैर्बकैरन्ये क्षीणभाषैस्तिमिङ्गिलैः शरभैर्महिषैः खड्गैर्गोवृषैर्गवयारुणैः शिवाभिराखुभिः केचित् त्रिकलाशैर्शशनैर्नरैः बस्तैरेके कृष्णसारैर्हंसैरन्ये च शूकरैः अन्ये जलस्थलखगैः सत्त्वैर्विकृतविग्रहैः सेनयोरुभयो राजन् विविशुस्ते ग्रतोग्रतः चित्रध्वजपटे राजन् नातपत्रैः सितामलैः महाधनैर्वज्रदण्डैर्व्यजनैर्बाहचामरैः वातोद्धूतोत्तरोष्णीशैर्
रचिर्भिर्वर्मभूषणैः स्फुरद्भिर्विशदैः शस्त्रैः सुतरां सूर्यरश्मिभिः देवदानववीराणां धजिन्यो पाण्डुनन्दन रेजतुर्वीर्मालाभिर्यादसाम्यव सागरो वैरैचनो बलिः सङ्ख्ये सोऽसुराणां च मूपतिः यानं वैहायसं नाम कामगम्मय निर्मितं सर्वसाङ्ग्रामिकोपेतं सर्वाश्चर्यमयं प्रभो अप्रतर्क्यमनिर्देश्यं दृश्यमानमदर्शनम् आस्थितस्तद्विनामाग्र्यं सर्वानीकाधिपैर्वृतः वालभ्यजनछात्राग्रे रेजे चन्द्र इवोदये तस्यासन् सर्वतो यानैर्यूथानं पतयोऽसुराः नमुचिः सम्बरो बाणो विप्रचित्तिरयो मुखाः विर्मूर्धा काननाभोथ प्रहेतिर्हेतिरिल्वलः शकुनिर्भूतसन्तापो वज्रदष्टो विरोचनः हयग्रीवः शङ्कुशिराः कपिलो मेघदुन्दुभिः तारकश्चक्रदृक्शम्भो निशुम्भो जम्भ उत्कलः अरिष्टोरिष्टनेमिश्च मयश्चातिपुराधिपः अन्ये पोलो मकालेया निवातकवचादयः अलब्धभागः सोमस्य केवलं क्लेशभागिनः सर्व एते रणमुखे बहुसो निर्जितामराः सिंहनादान् विमुञ्चन्तः शङ्खान् दध्मुर्महारवान् दृष्ट्वा सपत्नानूसिद्गान् बलभितकुपितो भृशाम् ऐरावतं दिक्कर्ण मारुढ शिशुभेश्वराट् यथा स्रवत्प्रस्रवण मुदयाद्रिमहर्पितः तस्यासन् सर्वतो देवा नानावाहध्वजायुधाः लोकपालः सह गणैर्वायवग्निवरुणादयः तेऽन्योन्यमभिसंसृत्य क्षिपन्तो मर्मभिर्मिथः आह्वयन्तो विशन्तोऽग्रे युयुधुर्द्वन्द्वयोधिनः युयोधबलिरिन्द्रेण तारकेण गुहोष्यत वरुणो हेतिनायुध्यन् मित्रो राजन् प्रहेतिना यमस्तु कालनाभेन विश्वकर्मा मयेन वै शम्बरो युयुधे त्वष्ट्रा सवित्रा तु विरोचनः अपराजितेन नमुचिर् अश्विनो वृषपर्वणा सूर्यो बलिसुतेर्देवो बाणज्येष्ठैः शतेन च राहुणा च तथा सोमः पुलोम्नायुधे निलः निशुम्भशुम्भयोर्देवे भद्रकाली तरस्वने वृषाकपिस्तु जम्भेन महिषेण विभावशुः इल्वलः सह वातापिर्ब्रह्मपुत्रैररिन्दम कामदेवेन दुर्मर्ष उत्कलो मातृभिः सह बृहस्पतिश्चोसनसा नरकेण शनैश्चरः मरुतो निवातकवचे कालयैर्वसवो मराः विश्वे देवास्तु पोलोमयि रुद्रः क्रोधवशैः सह त एवमाजा वसुरः सुरेन्द्र द्वन्द्वेन संहत्य च युध्यमानः अन्योन्यमासाद्य निजग्नुरोजसा जिगीषवस्तीक्ष्णसरासितोमरे भुषुण्डिभिश्चक्रगदर्ष्टिपट्टिशेः शक्त्युल्मुखे प्रासपरश्वधैरपि निस्त्रिंशभल्लैः परिघे समुद्गरैः सभिन्दिपालैश्च शिरांसि चिच्छिदुः गजास्तुरङ्गाः सरथः पदातयः सरोहवाः विविधा विखण्डिताः निकृत्तबाहुरुशिरोधराङ्घ्र यश्चिन्ध्वजेष्वासतनुत्रभूषणाः तेषां पदाघातरथाङ्गचूर्णिता दायोधनादुल्बण उत्थितस्तदा रेणुर्दिशः कम्द्युमणिं च छादयन् न्यवर्तता श्रुतिभिः परिप्लुता शिरोभिरद्धूतकिरीटकुण्डलेः संरम्भदिग्भिः परिदष्टदच्छदेः महाभुजैः साभरणैः सहायुधैः सा प्रास्त्रिता भूकरभोरुभिर्भवौ कबन्धास्तत्र चोत्पेतुः पतितस्त्वशिरोक्षिभिः उद्यतायुधदोर्दण्डैर्राधवन्तो भटान्हृदे
बलिर्महेन्द्रं दशभिस्त्रिभिरेवावतं शरेः चतुर्भिश्चतुरो वाहन् एकेरानो हमार्चयत् स तानपततः सक्रस्तावद्भिः शीघ्रविक्रमः चिच्छेद निशितैर्भल्लैर्सम्प्राप्तान् हसन्निव तस्य कर्मोत्तमं वीक्ष्य दुर्मशः शक्तिमाददे तां ज्वलन्तीं महोल्काभां हस्तस्थामच्छिनद्धरेः ततः शूलं ततः प्रासं ततस्तोमरमृष्टयः यच्छस्त्रं समाद्यद्यात् सर्वं तदच्छिनद्विभुः ससर्जाथासुरीं माया मन्तरधानगतोऽसुरः ततः प्रादुर्भुच्छेलः सुरानीकोपरिप्रभो ततो नेपेतुस्तरवो दह्यमानादवाग्निना शिलासण्टकशिखराश्चु चूर्णयन्त्यो दिशज्वलम् महोरगासमुत्पेतुर्दन्दशूकाः सुवृश्चिकाः सिंहव्याघ्रवराहश्च मर्दयन्तो महागजान् यातु धान्यश्च शतशः शूलहस्ता विवाससः छिन्दिभिन्धीति वादिन्यस्तथा रक्षो गणः प्रभो ततो महागणा व्योम्नि गम्भीरपरुषस्वनाः अंगारान्मुमुचुर्वातैर्राहतास्तनयित्नवः सृष्टो दैत्येन सुमहान् वह्निश्वसनसारथिः सांवर्तक इवात्युग्रो विबुधध्वजिनीमधात् ततः समुद्र उद्वेलः सर्वतः प्रत्यदृश्यत प्रचण्डवातैरुद्धूत तरङ्गावर्तभीषणः एवं दैत्यैर्महामायैर्लक्ष्यगतिभीषणैः सृज्यमानासु मायासु विषेधुः सुरसैनिकाः न तत्प्रतिविधिं यत्र विदुरिन्द्रादयो नृप ध्यातः प्रादुर्भूत्तत्र भगवान् विश्वभावनः ततः सुपर्णां सकृताङ्घ्रिपल्लवः पिशङ्गवासानवकञ्जलोचनः अदृश्यताष्टायुधबाहुरुल्लसत् श्रीकौस्तुभाग्नर्घ्यकिरीटकुण्डलः तस्मिन् प्रविष्टे सुरकूटकर्मजा मायाविनेशुरमहिना महीयसः स्वप्नो यथा हि प्रतिबोध आगते हरिस्मृतः सर्वविपद्विमोक्षणम् दृष्ट्वा मृधे गरुडवाहमिभारिवाह आविध्य शूलमहिनोदथ कालनेमिः तल्लीलया गरुडमूर्ध्नि पतद्गृहीत्वा तेनाह नृपसवाहमरिं त्रयधीशः माली सुमाल्यति बलो युधिपेततुर्य चक्रेण कृत्त शिरसावत माल्यवांस्ताम् आहत्य तिग्मगदया हनदण्डजेन्द्रम् तावच्छिरोच्छिनदरेर्नदतो ऋणाद्यः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे देवासुरसङ्ग्रामे दशमोऽध्यायः। अथैकादशोऽध्यायः। श्रीशुक उवाच अथोऽसुरः प्रत्युपलब्धचेतसः परस्य पुंसः परयानुकम्पया जग्नुर्भृशं शक्रसमीरणादयस्तांस्तान् रणे येरभिसंहतः पुरा वैरोचनाय संरब्धो भगवान् पाकशासनः उदयच्छत् यदा वज्रं प्रजाहाहेति चक्रुषुः वज्रपाणिस्तमाहेदं तिरस्कृत्य पुरस्थितं मनस्विनं सुसम्पन्नं विचरन्तं महामृधे नटवन्मूढमायाभिर्मायेशाननुजिगीयसे जित्वा बालान् निबद्धाक्षान् नटो हरति तद्धनम् आरोरुक्षन्ति मायाभिरुत्सिक्षन्ति ये दिवम् तान् दस्युन् विधुनोन्मज्ञान् पूर्वस्माच्च पदादधः सोऽहं धर्मायिनस्तेद्य वज्रेण शतपर्पणा शिरो हरिष्ये मन्दात्मन् घटस्वायातिभिः सह बलिरुवाच सङ्ग्रामे वर्तमानानां कालचोदितकर्मणां कीर्तिजयो जयो मृत्युः सर्वेषां शुरनुक्रमात् तदिदं कालरशनं जनाः पश्यन्ति शूरयः न हृष्यन्ति न शोचन्ते तत्र यूयमपण्डिताः
न वयं मन्यमानानाम् आत्मानं तत्र साधनं गिरो बहसादशोच्यानां गृह्णीमो मर्मताडनाः श्रीशुक उवाच इत्याक्षिप्य विभुं वीरो नाराचैर्वीरमर्दनः आकर्णपूर्णैर्हनदा क्षेपेराहतं पुनः एवं निराकृतो देवो वैरिणा तथ्यवादिना नामृष्यत्तद्धिक्षेपं तोत्राहत इव द्विपः प्राहरत्कुलिशं तस्मा अमोघं परमर्दनः सयानो न्यपतद्भूमो छिन्नपक्ष इवाचलः सखायां पतितं दृष्ट्वा जम्भो बलिसखा सुहृत् अभ्ययासो हृदं चक्षुर्हतस्यापि समाचरन् स सिंहवाह आसाद्य गदामुद्यम्यरन्हसा जत्रावताडयच्छक्रं गजं च सुमहाबलः गदाप्रहार व्यथितो भूषं विह्वलितो गजः जानुभ्यां धरणिं स्पृष्ट्वा कश्मलं परमं ययौ ततो रथो मातलिना हरभिर्दशशतैर्भृतः आनीतो द्विपमुत्सृज्य रथमारुरुहे विभुः तस्य तत्पूजयन् कर्म यन्तर्दानवसत्तमः शूलेन ज्वलता तं तो श्यमानो हनन्निधे सेहे रुजं सुदुर्मर्षां सत्त्वमाम्लम्ब्य मातलिः इन्द्रो जम्बस्य संक्रुद्धो वज्रेणापाहरच्छिरः जम्भं श्रुत्वा हतं तस्य यातयो नारदादृशेः नमुचिश्च बलः पाकस्तत्रापेतु स्वरान्विताः वचोभे परुषैरिन्द्रं दयन्तोष्यमर्मसु शरैरवाकिरन्मेघा धाराभिरिव पर्वत हरिन्दशशतान्याजो हर्यस्वस्य बलः सरैः तावदभिर्दयामाश युगपल्लघुहस्तवान् शताभ्यां मातलिं पाको रथं सावयकं पृथक् कृत्सन्धमानोक्षेण तदभूतमभूद्रणे नमुचिः पञ्चदशभिः स्वर्णपुङ्ख्यर्महेषुभिः आहत्य व्यनदन् संख्ये सतो य इवतो यदः सर्वतः सरकूटेन शक्रं शरथसारथिं छादयामासुरसुराः प्राविट्सूर्यमिवाम्बुदाः अलक्षयन्तस्तमतीव विह्वला विचुक्रसुरदेवगणा सहानुगा अनायकः शत्रुबलेन निर्जिता वणिक्पथा भिन्ननवो यथाणवे ततस्तुरासाडिसुबद्धपञ्चरात् विनिर्गता सा स्वरथध्वजाग्रणी बभौ दिशः खं पृथिवीं च रोचयन् स्वतेजसा सूर्य इव क्षपात्यये निरीक्ष्य पृतनां देवः परैरभ्यर्थितां रणे उदयच्छत्रिपुं हन्तुं वज्रं वज्रधरोरुषा स तेनैवाष्टधारेण शिरसि बलपाकयोः ज्ञातीनां पश्यतां राजन् जहार जनयन् भयम् नमुचिस्तद्वधं दृष्ट्वा शोकामर्षरुषान्वितः जिघांसुरिन्द्रनिपते चकार परमोद्यमम् अस्मसारमयं शूलं घण्टाबद्धेमभूषणं प्रगृह्याभ्यद्रवत्क्रुद्धो हतोषीतिव तर्जयन् प्राहिणो देवराजाय निनदन् मृगराडिव तदा पतत् गगनतले महाजवं विच्छिच्छदे हरिषुभिः सहस्रधा तमाहन्निपाकुलिशेन कन्धरे रुषान्वितस्त्रिदशपते शिरोहरन् न तस्य हि त्वचमपि वज्र ऊर्जितो विभेदयः सुरपतिनोजसेरितः तदद्भुतं परमत वीर्यवृत्रभित् तिरस्कृतो नमुचिशिरोधरत्वचा तस्मादिन्द्रो विवेच्छत्रोर्व्रज्रः प्रतिहतो यतः किमिदं देवयोगेन भूतं लोकविमोहनम् येन मे पूर्वमद्रीणां पक्षच्छेदः प्रजात्यये कृतो निविशतां भारः पतत्रः पततां भुवि तपःसारमयं त्वाष्ट्रं वृत्रो येन विपाटितः अन्ये चापि बलोपेता सर्वास्त्रे रक्षयत्वचः
सोऽयं प्रतिहतो वज्र मया मुक्तो सुरोल्पके नाहं तदा ददे दण्डं ब्रह्मतेजोऽप्यकारणम् इति शक्रं विषीदन्तम् आह वागशरीरिणि नायं शुष्के रथो नाद्रैर्वदमर्हति दानवः मयास्मै यद्वरो दत्तो मृत्युर्नेवार्धशुष्कयोः अतोऽन्यश्चिन्तनीयस्ते उपायो मघवन् रिपोः तां देवीं गिरमाकर्ण्य मघवान् सुसमाहितः ध्यायन् फेनमथा पश्यत् उपाय भूयात्मकम् न शुष्केन चान्द्रेण जहार न मुचिः शिरः तं तुष्टुवुर्मुनिगणा माल्यश्चावकिरन् विभुं गन्धर्वमुख्यो जगतुर्विश्वावसु परावसु देवं दुन्दुभयो नेदुर्न तक्यो न नृतुर्मुदा अन्यप्येवं प्रतिद्वन्द्वा वायवग्निवरुणादयः सुदयामासुरस्रोघिर्मृगान् केशरिणो यथा ब्रह्मणापेषितो देवान् देवर्षि नारदो नृप वारयामास विबुधान् दृष्ट्वा दानवसंशय नारद उवाच भवद्भिर्मृतं पाप्तं नारायणभुजाश्रये श्रिया समेधितः सर्व उपारमदविग्रहात् श्रीशुक उवाच संयम्य मन्युसंरम्भं मानयन्तो मुनिर्वचः उपगीयमानानुचैर्ययुः सर्वे त्रिविष्टप ये वशिष्ठारणे तस्मिन् नारदानुमतेन ते बलिं विपन्नमादाय अस्तं गिरिमुपागमन् तत्रा विनष्टावयवान् विद्यमानशिरोधरान् उशनाजीवयामास सञ्जीविन्या स्वविद्यया बलिश्चोषणशास्त्रिष्टः प्रत्यापन्नेन्द्रियस्मृतिः पराजितोऽपि नाखिद्य लोकतत्त्वविचक्षणः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे देवासुरसंग्रामे 11 अथ 12 श्रीबादरायणिरुवाच विषध्वजो निशम्येदं योषितरूपेण दानवान् मोहयित्वा सुरगणान् हरिः सोममपाययत् वृषमारुह्य गिरिशः सर्वभूतगणैर्वृतः सह देव्या ययो द्रष्टुं यत्रास्ते मधुसूदनः सभाजितो भगवता सादरं सोमया भवः सोपविष्ट उवाचेदं प्रतिपूज्य स्मयन् हरिम् श्रीमहादेव उवाच देवदेव जगद्व्यापिन् जगदीश जगन्मय सर्वेषामपि भावानां त्वमात्मा हेतुरीश्वरः आद्यन्तावस्य यन्मध्यम् इदमन्यदहं बहिः यतोऽप्ययस्य नैतानि तत्सत्यं ब्रह्मचिद्भवान् तवैव चरणाम्भोजं श्रेयस्कामानिराशिषः विसृज्यो भयतः संगं मुनयः समुपासते त्वं ब्रह्म पूर्णममृतं विगुणं विशोकम् आनन्दमात्रमविकारमनन्यदन्यत् विश्वस्य हेतुहृदयस्थितिसंयमानम् आत्मेश्वरश्च तदपेक्षतया नपेक्ष एकस्त्वमेव सदसद्वयमद्वयं च स्वर्णं कृताकृतमिवेह न वस्तु भेदः अज्ञानतस्त्वयि जनिर्विहितो विकल्पो यस्मात् गुणैर्व्यतिकरो निरुपाधिकस्य त्वां ब्रह्म केचिदवयन्त्युत धर्ममेक एके परं सदसतो पुरुषं परेशम् अन्ये वयन्ति नवशक्तियुतं परं त्वां केचिन्महापुरसमव्ययमात्मतन्त्रम् नाहं परायुर्षयो न मरीचमुख्या जानन्ति यद्वरचितं खलु सत्त्वसर्गा यन्मायया मुसितचेतस ईश दैत्यम् अर्त्यादयः किमुत शाश्वतभद्रवृत्ता
स त्वं समीहितमदस्तिति जन्मनाशं भूते हितं च जगदो भवबन्धमोक्षौ वायुर्यथा विशतिखं चचारराख्यं सर्वं तदात्मकतयावगमो वरुन्से पतारा मया दृष्टा रममाणस्य ते गुणे सोऽहं तद्द्रष्टुमिच्छामि यत्ते योऽसिद्वपुर्थितं येन सम्मोहिता दैत्याः पायिताश्चामृतं सुराः तद्दिदृक्षव आयातः परं कौतूहलं हिनः। श्रीशुक उवाच एवमभ्यर्थितो विष्णुर्भगवान् शूलपाणिना प्रहस्य भावगम्भीरं गिरिशं प्रत्यभाषत। श्रीभगवानुवाच कौतूहलाय दैत्यानां योऽसि द्वेषो मया कृतः पश्यतासुरकार्याणि गते पीयूषभाजने तत्तेऽहं दर्शयिष्यामि ददृक्षोऽसुरसत्तमा कामिनां बहुमन्तव्यं सङ्कल्प प्रभवोदय। श्रीशुक उवाच इति ब्रुवाणो भगवांस्त तत्रैवान्तरधीयत सर्वतश्चारयं चक्षुर्भव आस्ते सहो मया ततो ददर्शो पवने वरस्त्रियां विचित्रपुष्पारुणपल्लवद्रुमे विक्रीडितं कन्दुकलीलया लसत् दुकूलपर्यस्तनितम्भमेखलाम् आवर्तनोद्वर्तनकम्पितस्तन् प्रकृष्टहारोरुभरे पदे पदे प्रभज्यमानमिव मध्यतश्चलत् पदप्रवालं नयतिं ततस्ततः दिक्षु भ्रमत्कन्दुकचापलैर्भृशं प्रोद्विग्नतारायतलोललोचनां स्वकर्णविभ्राजितकुण्डलोलसत् कपोलनीलालकमण्डिताननां स्लथद्दुकूलं कबरीं च विच्युतां संहतिं वामकरेण वल्गुना विनिघ्नति मन्यकरेण कन्दुकं विमोहयन्तीं जगदात्ममायया तां वीक्ष्य देव इति कन्दुकलीलयेषत् व्रीडास्फुटस्मितविसृष्टकटाक्षमुष्टः स्त्रीप्रेक्षणप्रतिसमीक्षणविह्वलात्मा नात्मानमन्तिक उमां स्वगणाश्च वेद तस्याः कराग्रात् स तु कन्दुको यदा गतो विदूरं तमनुव्रजस्त्रियाः वासः ससूत्रं लघुमारुतो हरत् भवस्य देवस्य किलानुपश्यतः एवं तां रुचिरापाङ्गीं दर्शनीयां मनोरमां दृष्ट्वा तस्यां मनश्चक्रे विसज्जत्यां भवः किल तया पार्थितविज्ञानस्तत्कृतस्मरविह्वलः भवान्या अपि पश्यन्त्या गतह्रीस्तत्पदं ययौ सा तमायान्तमालोक्य विवस्त्रावृडिताभृशं निलीयमाना वृक्षेषु हसन्तेनान्वितष्ठत तामन्वगच्छ भगवान् भवः प्रमुसितेन्द्रियः कामस्य च वशं नीतः करेणुमिव यूथपः सोऽनुव्रज्याति वेगेन गृहीत्वा निच्छतिं श्रियं केशबन्ध उपानीय बाहुभ्यां परिसस्वजे सोपगूढा भगवता करिणाकर्णी यथा इतस्ततः प्रसर्पन्ते विप्रकीर्णशिरोरुहा आत्मानं मोचयित्वाङ्गं सुरर्षभजभुजान्तरात् प्राद्रवत्सा पृथुर्षोणि मायादेव विनिर्मिता तस्यासोपदविं रुद्रो विष्णोर्भूतकर्मणः प्रत्यपद्यत कामेन वैरिणेव विनिर्जितः तस्यानुधावतो रेतस्कन्दामोघरेतसः शुष्मिणो योथपस्येव वासितामनुधावतः
यत्र यत्रापतन्मह्यां रेतस्तस्य महात्मनः तानि रूप्यस्य हेन्मश्च क्षेत्राण्यासन् महीपते सरित्सरत्सु शैलेषु वनेषूपवनेषु च यत्र क्वचासन्नृष्ट यतस्तत्र सन्नितो हरः स्कन्ने रेतसि सोपस्य आत्मानं देवमायया जडीकृतं नृपश्रेष्ठ सन्न्यवर्तत कस्मलात् अथावगतमाहात्म्य आत्मनो जगदात्मनः अपि ऋग्येरवीर्यस्य न मेने तदुहाद्भुतम् तमविक्लमवीडाम आलक्ष्य मधुसूदनः उवाच परमप्रीत बिभ्रत स्वां पौरुषीं तनूम् श्रीभगवानुवाच दिष्ट्या त्वं विबुधश्रेष्ठ स्वां निष्ठामात्मना स्थितः यन्मे श्रीप्रूपया स्वैरं मोहितोऽप्यङ्गमायया को नु मेतितरेन्मायां विषक्तस्वधृते पुमान् तास्तान् विसृजतिं भावान् दुस्तरामकृतात्मभिः सेयं गुणमयी माया न त्वामभिभविष्यते मया समेता कालेन कालरूपेण भागसः श्रीशुक उवाच एवं भगवता राजन् श्रीवत्साङ्केन सत्कृतः आत्मन्त्यब्दं परिक्रम्य सगणः स्वालयं ययौ आत्मांशभूतां तां मायां भवानीं भगवान् भवः शंशतां ऋषिमुख्यानां प्रीत्या चष्ठात भारत अपि व्यपश्यस्त्वमजस्य मायां परस्य पुंसः परदेवताया अहं कलाना नृषभो विमुह्ये यया वसोऽन्ये किमुता स्वतन्त्रा यं मा पृच्छस्त्वमुपेत्ययोगात् समासहस्रान्त उपारतं वै स एष साक्षात् पुरुषः पुराणो न यत्र कालो विशते न वेदः श्रीशुक उवाच इति तेभिहतस्तात विक्रमः सारङ्गधन्वनः सिन्धोर्निर्मथने येन धृतः पृष्ठे महाचलः एतन्मुहुः कीर्तयतो न शृण्वतो न ऋष्यते जातु समुद्यमः क्वचित् यदुत्तमश्लोकगुणानुवर्णनं समस्तसंसारपरिश्रमापहम् असदविषमङ्घ्रिभावगम्यं प्रपन्नान् नृतममरवर्यानाशयत् सिन्धुमध्यम् कपटयुवतिवेषो मोहयन्यः सुरारीस्तमहमुपसृतानां कामपूरं नतोऽस्मि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे शङ्करमोहनं नाम 12ोऽध्यायः अथ 13ोऽध्यायः श्रीशुक उवाच मनुर्विवस्वतः पुत्रः श्राद्धदेव इति श्रुतः सप्तमो वर्तमानो यस्तत्पत्या निमेषणो इक्ष्वाकुर्नभगश्चैव धृष्टः सर्यातिरेव च नरिष्यन्तोऽथ नाभागः सप्तमोदिष्ट उच्यते करुषश्च पृषध्रश्च दशमो वसुमान् स्मृतः मनुर्वैवस्वतस्यैते दशपुत्रः परन्तप आदित्यावसवो रुद्रा विश्वे देवाः मरुद्गणाः अश्विना वृभवो राजन् निद्रस्तेषां पुरन्दरः कश्यपोत्रे वसिष्ठश्च विश्वामित्रोऽथ गौतमः जमदग्निर्भरद्वाज इति सप्तर्षयः स्मृताः अत्रापि भगवन् जन्म कश्यपाददितेरभूत् आदित्यानाम वरजो विष्णुरवामनरूपधृक् संक्षेपतो मयोक्तानि सप्तमन्वन्तराणि च भविष्याण्यद्वक्ष्यामि विष्णो सत्यान्वितानि च विवस्वतश्च द्वैजाये विश्वकर्मसुते उभे संज्ञां छाया च राजेन्द्र ये प्रागभ्यते तव तृतीयां वडवामेके तासां संज्ञा सुतास्त्रयः यमो यमी श्राद्धदेवश्छाया याश्च शितांशिणो
सावर्णस्तपति कन्या भार्या संवर्णस्य या शनैश्चरस्तृतीयो भूदश्विनो वडवात्मजौ अष्टमेनन्तर आयाते सावर्णिर्भविता मनुः निर्मोकविरजस्काद्यः सावर्णिर्तनया नृप तत्र देवः सुतपसो विरजा अमृतप्रभाः तेषां विरोचनसुतो बलिरिन्द्रो भविष्यति तत्त्वे मां याचमानाय विष्णवे यः पदत्रयम् राद्धमिन्द्रपदं हित्वा ततः सिद्धमवाप्स्यसे योऽसो भगवता बद्धा प्रीतेन सुतले पुनः निवेशितोऽधिके स्वर्गादधुनास्ते स्वराडिव गालवो दीप्तिमान् रामो द्रोणपुत्रः कृपस्तथा ऋष्यशृङ्गपितास्माकं भगवान् बादरायणः इमे सप्तर्षयस्तत्र भविष्यन्ति स्वयोगतः इदानीमासते राजन् स्वे स्व आश्रममण्डले देवगुह्यात् सरस्वत्यां सार्वभौम इति प्रभुः स्थानं पुरन्दराधृत्वा बलये दास्यतीश्वरः नवमो दक्षसावर्णिर्मनुवरुणः सम्भवः भूतकेतुर्दीप्तकेतुर् इत्याद्यास्तत्सुता नृप पारामचिगर्भाद्या देवा इन्द्रोद्भुतस्मृतः द्युतिमत्प्रमुखास्तत्र भविष्यन् ऋषयस्ततः आयुष्मतोऽम्बुधारायां ऋषभो भगवत्कला भविता येन संराद्धां त्रिलोकीं भोक्ष्यतेऽद्भुतः दशमो ब्रह्मसावर्णिर्रूपश्लोकसुतो महान् तत्सुता भूरिषेणाद्या हविस्मत्प्रमुखाद्विजाः हविष्मान् सुकृतिः सत्यो जयो मूर्तिस्तदा द्विजाः सुवासन विरुद्धाद्या देवा शम्भुसुरेश्वरः विश्वक्षेनो विशूच्यां तो शम्भो सख्यं करिष्यते जातः स्वांशेन भगवान् गृहे विश्वसिजो विभुः मनुर्वे धर्मसावणिर्रेकादशम आत्मवान् अनागतास्तत्सुताश्च सत्यधर्मादयो दश विहङ्गमाः कामगमा निर्वाणरुचयः सुराः इन्दश्च वैधितस्तेषां ऋषयश्चारुणादयः आर्यकस्तुतस्तत्र धर्मसेतुरिति स्मृतः वैधृतायां हरिरंश त्रिलोकीं धारयिष्यति भविता रुद्रसावर्णे राजन् द्वादशमो मनो देववानुपदेवश्च देवश्रेष्ठादयः सुताः ऋतधामा च तत्रेन्द्रो देवाश्च हरितादयः ऋषयश्च तमो मूर्तिस्तपस्वाग्निभ्रकादयः स्वाधामाख्यो हरेरंशः साधयिष्यति तन्मनोः अन्तरं सत्यसहसा सुनितायः सुतो विभुः मनुस्त्रयोदशो भाभ्यो देवसावर्णिरात्मवान् चित्रसेन विचित्राद्या देवसावर्णिर्देहजाः देवः सुकर्म सुत्रामा संज्ञा इन्द्रो दिवस्पतिः निर्मोकतत्त्वदर्शाद्या भविष्यन् ऋषयस्तदा देवहोत्रस्य तनया उपहर्ता दिवस्पतेः योगेश्वरो हरेरंसो बृहत्यां सम्भविष्यते मनुर्वा इन्द्रसावणिर्चतुर्दशम एष्यति उर्गम्भीरबुद्ध्याद्या इन्द्रसावणिर्विर्यजाः पवित्रा चाक्षुषा देवः शुचिरिन्द्रो भविष्यति अग्निर्बाहुः शुचिः शुद्धो माघधाद्या तपस्विनः सत्रायणस्य तनयो बृहद्भानुस्तदा हरिः वितानायं महाराजा क्रियातन्तुन्वितायिता राजश्चतुर्दशैतानि त्रिकालनुगतानि ते प्रोक्तान्येभिर्मितः कल्पो युगसहस्रपर्ययः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मन्वन्तर्वर्णनं नाम त्रयोदशोऽध्यायः। अथ चतुर्दशोऽध्यायः। राजोवाच मन्वन्तरेषु भगवन्यथा मन्वादयिस्त्विमे यस्मिन् कर्मणि ये येन नियुक्ता तद्वदस्व मे। ऋषिरुवाच मनवो मनुपुत्राश्च मुनयश्च महीपते इन्द्रः सुरगणाश्चैव सर्वे पुरुषशासनः यज्ञादयो याः कथिताः पौरुष्यस्तनवो नृप मन्वादयो जगद्यात्रां नयन्त्याभिप्रचोदिताः चतुर्युगान्ते कालेन ग्रस्ताच्छ्रुतिगणान्यथा
तपसा ऋषियो पश्यन् यतो धर्मः सनातनः ततो धर्मं चतुष्पादं मनवो हरणोदिताः युक्ताः सञ्चारयन्त्यद्धा स्वे स्वे काले महिं नृप पालयन्ति प्रजापाला यावदन्तं विभागशः यज्ञभागभुजो देवा ये चेतत्रान्विताश्च ते इन्द्रो भगवता दत्तां त्रैलोक्यश्रियमूर्जितां भुञ्जानः पाति लोकास्त्रीन् कामं लोके प्रवर्षते ज्ञानं चानुयुगं ब्रूते हरिसिद्ध्वस्वरूपधृक् ऋषिरूपधरः कर्म योगं योगेशरूपधृक् सर्गं प्रजेशरूपेण दस्युन्हन्यात् स्वराट् वपुः कालरूपेण सर्वेषां भावाय पृथग्गुणः स्तूयमानो जनेरेभिर्मायाया नामरूपया विमोहितात्मभिर्नाद दर्शनेन च दृश्यते एतत्कल्पविकल्पस्य प्रमाणं परिकीर्तितं यत्र मन्वन्तरण्याहुश्चतुर्दश पुराविदः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे चतुर्दशोऽध्यायः। अथ पंचदशोऽध्यायः। राजोवाच बलिः पदत्रयं भूमेः कस्माद्धरिरचायत भूत्वेश्वरः कृपणवल्लब्धार्पोऽपि बबन्धतम् एतद्वेदुतुमिच्छामो महत्कौतूहलं हिनः यज्ञेश्वरस्य पूर्णस्य बन्धनं चाप्यनागसः। श्रीशुक उवाच पराजितश्रीरशुभिश्च हापितो हिन्द्रेण राजन् ऋगुभिः सजीवितः सर्वात्मना तान् भजद्भृगुन्बलिः शिष्यो महात्मार्थनिवेदनेन तं ब्राह्मणा भृगवः प्रियमाणा आजायन् विश्वजिता त्रिणाकं जिगीषमाणं विधिनाभिषिच्य महाभिषेकेण महानुभावा ततो रथः काञ्चन पट्टनद्धो हयाश्च हर्यस्वतुरङ्गवर्णाः ध्वजश्च सिंहेन विराजमानो हुताशनादासः हविर्भिरिष्टात् धुनश्च दिव्यं पुरटोपनद्धं तूणावरिक्तो कवचं च दिव्यं पितामहस्तस्य ददौ च मालां मम्लानपुष्पां जलजं च शुक्रः एवं स विप्रार्जितयोधनास्थ तेः कल्पितस्त्वस्तनयोथ विप्रान् प्रदक्षिणीकृत्य कृतप्रणामः प्रहरादमामन्त्य नमश्चकार अथारुह्य रथं दिव्यं भृगुदत्तं महारथः शुश्रुग्धरोत सन्नह्य धन्वी खङ्गे धृते श्रुधिः हेमाङ्गदलसद्वाहो स्फुरन्मकरकुण्डलः रराजरथमारूढो धिष्ण्यस्थ इव हव्यवाट् तुल्यैर्श्वर्यबलश्रीभिः स्वयूथैर्दैत्ययूथपैः पिबद्भिरिव खं दिग्भिर्दहद्भिः परिधीनिव वृतो विकर्षन् महतीम् आसुरीं ध्वजिनीं विभुः यया विद्रपुरीं श्रद्धां कम्पयन्निवरोदसी रम्यामुपवनोद्याने श्रीमद्भिर्नन्दनादिभिः कूजद्विहङ्गमिथुनैर्गायन्मत्तमधुव्रतेः प्रबालफलपुष्पोरो भारशाखामरद्रुमेः हंससारसचक्राभ कारण्डवकुलाकुलाः नलिन्यो यत्र क्रीडन्ति प्रमदः सुरसेविताः आकाशगङ्गया देव्यावृतां परिखभूतया प्राकरेणाग्निवर्णेन शाट्टलेनोन्नतेन च रुक्मपट्टकपाटैश्च द्वारे स्फटिकगोपुरेः जुष्टां विभक्तप्रपथां विश्वकर्म विनिर्मितां सभाचरत्वररथ्याढ्यां विमानैर्न्यबुधैर्युतां सिङ्गाटकैर्मणिमयैर्वज्रमिद्रुमवेदिभिः यत्र नित्यवयोरूपः श्यामाभिर्जवाससः भ्राजन्ते रूपवन्नाद्यो ह्यर्चिर्भिरिव वह्नयः शुरश्रीकेशबिभ्रष्टन् नवसौगन्धिकस्रजां यत्रामोदमुपादाय मार्ग आवाति मारुतः हेमजालाक्ष निर्गच्छत् धूमेन गुरुगन्धिना पाण्डुरेण प्रतिच्छन्न मार्गे यान्ति सुरप्रियाः
मुक्तापितानिर्मणिहेमकेतुभिर्नानापताकाबलभिभिरावृताम् शिखण्डिपारावतभृङ्गनादिताम् वैमानिकस्त्रीकलगीतमङ्गलाम् मृदङ्गशङ्खानकदुन्दभिश्वने सतालवीणामुरजर्ष्टिवेणुभिः नृत्यैः सवाद्यैरुपदेवगीतकैर्मनोरमां स्वप्रभयाजितप्रभाम् यां न व्रज्यन्त्यधर्मिष्ठः खलाभूतद्रुहशठाः मानिनः कामिनो लुब्धा एभिर्हीना व्रजन्ति यत् तां देवधानीं सबरूथिनीपतिर्बहिः समन्तात्रुरुधे पितन्यया आचार्य दत्तं जलजं महास्वनं दत्मो प्रयुज्यन् भयमिन्द्रयोषितम् मघवास्तमभिप्रेत्य बले परममुद्यमम् सर्वदेवगणोपेत गुरुमेतदुवाचः भगवन्नुद्यमो भूयान् बलेर्नः पूर्ववैरिणः अविषयमिमं मन्ये केनाशित्तेजसोर्जितः नैनं कश्चित् कुतो वापि प्रतुभ्योढुमधीश्वरः पिबन्निव मुखेनेदं लिहन्निव दिशो दश दहन्निव दिशो दृग्भे संवर्ताग्निरिवोत्थितः ब्रूहि कारणमेतस्य दुर्धस्तस्य मद्रिपोः ओजः सहो बलं तेजो यत् समुद्यमः गुरुरुवाच जानामि भगवन् छत्रोरुन्नतेरस्य कारणम् शिष्यायोपभृतं तेजो भृगुर्ब्रह्मवादिभिः भवद्विधो भवन् वापि वर्जयित्वेश्वरं हरें नास्य शक्तः पुरस्थातुं कृतान्तस्य यथा जनाः तस्मान्निलयमुत्सृज्य यूयं सर्वे त्रिविष्टपम् यातकालं प्रतीक्षन्तो यथ शत्रो विपर्ययः एष विप्रबलोदर्कः सम्प्रत्युर्जितविक्रमः तेषामेवापमानेन सानुबन्धो विनङ्क्षयति एवं सुमन्त्रितार्थास्ते गुरुणार्थानुदर्शिना हित्वा त्रिविष्टपं जग्मुर्गीरवाणः कामरूपिणः देवैश्वथनिलेनेषु बलिर्वेरोचनः पुरीं देवधानिमधिष्ठाय वशं निन्ये जगत्त्रयम् तं विश्वजैनं शिष्यं भृगवः शिष्यवत्सलाः शतेन हयमेधानां नुव्रतं मयाजयन् ततस्तदनुभावेन भुवनत्रयविश्रुतां कीर्तिं दिक्षु वितन्वानः सरेज उडरादिव बुभुजे च श्रियं श्रद्धां द्विजदेवोपलम्भितां कृतकृत्यमिवात्मानं मन्यमानो महात्मनाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 8 स्कन्धे 15 अथ 16 श्रीशुक उवाच एवं पुत्रेषु नष्टेषु देवमातादितिस्तदा हृते त्रिविष्टपे दैत्येः पर्यतप्यदनाथवत् एकदा कश्यपस्तस्य आश्रमं भगवानगात् निरुत्सवं निरानन्दं समाधेर्विरतश्चिरात् सपत्नीं दीनवदनां कृतासनपरिग्रह सभाजितो यथा न्यायमिदमाह कुरुद्वः अप्यभद्रं न विप्राणां भद्रे लोके धुनागतं न धर्मस्य न लोकस्य मृत्योश्छन्दानुवर्तिनः अपि वा कुशलं किञ्चित् गृहेषु गृहमेधिनी धर्मस्यार्थस्य कामस्य यत्र योगो ह्ययोगिनाम् अपि वा तिथयो भेत्य कुटुम्बासक्तया त्वया गृहादपूजिता यातः प्रयुत्थानेन वा क्वचित् गृहेषु येष्वतिथयो नार्चितः सलिलेरपि यदि निर्यान्ति ते नूनं फेरुराजगृहोपमाः अप्यग्नयस्तु वेलायां न हुताः विशासति त्वयोद्विग्निधिया भद्रे प्रोषिते मयि कर्हि चेत् यत्पूजया कामधुग्ना याति लोकान् गृहान्वितः ब्राह्मणोऽग्निश्च वै विष्णोः सर्वदेवात्मनो मुखम् अपि सर्वे कुशलीनस्तव पुत्रा मनुष्विनी लक्षये स्वस्तमात्मानं भक्त्या लक्षणैरहम् अदितिरुवाच भद्रं द्विजगवां ब्रह्मधर्मस्यास्य जनस्य च त्रिवर्गस्य परं क्षेत्रं गृहमेधिन् गृहा इमे अग्नयो तिथयो भृत्या भिक्षवो ये च लिप्सवः सर्वं भगवतो ब्रह्मन् ननु ध्यानं न ऋष्यते
को नु मे भगवन् कामो न सम्पद्येत मानसः यस्या भगवन् प्रजाध्यक्ष एवं धर्मानुप्रभाषते तवैव मारीच मनः शरीरजा प्रजा इमा सत्त्वरजस्तमोजुषः समो भवांस्तास्तव सुरादिषु प्रभो तथापि भक्तं भजते महेश्वरः तस्मादीश भजन्त्या मे श्रेय चिन्तय सुव्रत हृतश्रियो हृतस्थानन् सपत्ने पाहि न प्रभो परैर्विवासिता साहं मग्नाभ्यसनसागरे ऐश्वर्यं श्रेयसस्थानं हृतानि प्रबलैर्मम यथा तानि पुनः साधो प्रपद्येरन ममात्मजाः यथा विदेह कल्याणं धिया कल्याणकृतं श्रीशुक उवाच एवमभ्यर्थितो दित्याकस्तमाः स्मयन्निव अहो मायाबलं विष्णो स्नेहबद्धमिदं जगत् क्व देहो भौतिको नात्मा क्वाचात्मा प्रकृतेः परः कस्य कैपतिपुत्राद्या मोह एव हि कारिणाम् उपतिष्ठस्व पुरुषं भगवन्तं जनार्दनं सर्वभूतगुहावासं वासुदेवं जगद्गुरुं स विधास्यति ते कामन् हरिर्दीनानुकम्पनः अमोघा भगवभक्तिर्नेतरेति मतिर्मम अदितिरुवाच केनाहं विधिना ब्रह्मन्नुपस्थास्ये जगत्पते यथा मे सत्यसङ्कल्पो विदध्यात् समनोरथम् आदिसत्त्वं द्विजश्रेष्ठं विधिं तदुपधावनम् आशुतुष्यति मे देवः सीदन्त्यः सह पुत्रकेः कश्यप उवाच एतन्मे भगवान् पृष्टः प्रजाकामस्य पद्मजः यदा हते प्रवक्ष्यामि व्रतं केशवतोषणम् फाल्गुनस्यामले पक्षे द्वादशाहं प्रयोव्रतः अर्चयेदरविन्दाक्षं भक्त्या परमयान्वितः सिनीवाल्यं मृदा लिप्य स्नायातक्रोड्विदीर्णया यदि लभ्येत वैस्तो तस्येतं मन्त्रमुदीरयेत् त्वं देव्यादिवराहेण रसाय स्थानमिच्छत उद्धृतासि नमस्तुभ्यं पाप्मानं मे प्रणाशय निवृत्तितात्मनियमो देवमर्चेत समाहितः अर्चायं स्थण्डिले सूर्ये जले वह्नो गुरावपि नमस्तुभ्यं भगवते पुरुषाय महीयसे सर्वभूतनिवासाय वासुदेवाय साक्षिणे नमो व्यक्ताय सूक्ष्माय प्रधानपुरुषाय च चतुर्विंशगुणज्ञाय गुणसङ्ख्यानहेतवे नमो द्विशीर्ष्णेतिपदे चतुःशृङ्गाय तन्तवे सप्तहस्ताय यज्ञाय त्रयीविद्यात्मने नमः नमः शिवाय रुद्राय नमः शक्तिधराय च सर्वविद्याधिपतये भूतानां पतये नमः नमो हिरण्यगर्भाय प्राणाय जगदात्मने योगेश्वर्य शरीराय नमस्ते योगहेतवे नमस्त आदिदेवाय साक्षिभूताय ते नमः नारायणाय ऋषये नराय हरये नमः नमो मरकतश्याम वपुषेऽधिगतश्रिये केशवाय नमस्तुभ्यं नमस्ते पीतवाससे त्वं सर्ववरदः पुंसां वरेण्य वरदर्शभः अतस्ते श्रेयसे धीरः पादरेणुमुपासते अन्ववर्तन्त यद्देवः श्रीश्च तत्पादपद्मयोः स्पृहयन्त इमां मोदं भगवान् मे प्रसीदताम् एतैर्मन्त्रैर्हृषीकेशम् आवाहन पुरस्कृतम् अर्चये श्रद्धया युक्तः पाद्योपस्पर्शनादिभिः अर्चित्वा गन्धमालाद्ये पयसा स्पनयेद्विभुम् वस्त्रोपवीताभरण पाद्योपस्पर्शनेस्ततः गन्धधूपादिभिर्चाचेत् द्वादशाक्षरविद्यया श्रितं पयसि नैवेद्यं साल्यन्नं विभवेशते स्वसर्पिः सगुडं दत्त्वा जुहुयान्मूलविद्यया निवेदितं तद्भक्ताय दद्यादभुञ्जीत वा स्वयं दत्त्वा च नमर्चित्वा ताम्बूलं न निवेदयेत् जपेद्दष्टोत्तरशतं स्तुवीतस्तुतिभिः प्रभुं कृत्वा प्रदक्षिणं भौमो प्रणमेददण्डमन्मुदा कृत्वा शिरसि तच्छेषां देवमुद्वासयेत्ततः द्वयवरान् भोजयेद्विप्रान् पायसेन यथोचितं भुञ्जीत तैरनुज्ञातः शेषं श्रेष्ठः सभाजितेः ब्रह्मचार्यद्यद्रात्र्यां शोभूते प्रथमे हनि स्नातः शुचिर्यथोक्तेन विधिना सुसमाहितः पयसा स्नापयित्वा चेद्यावदव्रतसमापनम् पयो भक्षो व्रतमिदं चरेद्विष्णवर्चनाधृतः
पूर्ववजुहुयादग्निं ब्रह्मणाश्चापि भोजयेत् एवं त्वहरः कुर्यात् द्वादशाहं पयोव्रतः हरेराधनं होममर्हणं द्विजतर्पणं प्रतिपद्यनिमारभ्य यावच्छुक्लत्रयोदशी ब्रह्मचर्यमधस्वप्नं स्नानं त्रिश्रवणं चरेत् वर्जयेदशदालापं भोगानुच्चावसांस्तथा अहिष्णः सर्वभूतानां वासुदेवपरायणः त्रयोदशमथो विष्णुः स्नप्ननं पञ्चकैर्विभो कारयेच्छास्त्रदृष्टेन विधिना विदिको विदेः पूजां च महतीं कुर्याद् वित्तसाठ्यविवर्जितः चरुं निरूप्य पयसि सिपिविष्टाय विष्णवे क्षितेन तेन पुरुषं यजेत सुसुमाहितः नैवेद्यं चातिगुणवत् दद्यात् पुरुषतुष्टिदम् आचार्यं ज्ञानसम्पन्नं वस्त्राभरणधेनुभिः तोषयेद्वित्तिजश्चैव तद्विद्याराधयन् हरे भोजयेत्तान् गुणवत्ता दद्दनेन शुचिस्मते अन्याश्च ब्राह्मणान् शक्त्या ये चेतत्र समागतः दक्षिणां गुरवे दद्यात् दृग्भ्यश्च यथार्हतः अन्नाद्येनाश्वपाकाश्च प्रीणयेत् समुपागतान् भुक्तवत्सु च सर्वेषु दीनान्धकृपणेषु च विष्णोस्तत्प्रीणनं विद्वान् भुञ्जीत सह बन्धुभिः नित्यवादित्रगीतैश्च स्तुतिभिः स्वस्तिवाचकैः कारयेत्तत्कथाभिश्च पूजां भगवतोन्वहम् एतत्पयोव्रतं नाम पुरुषाराधनं परं पितामहेनाभिहितं मया ते समुदाहृतं त्वं चानेन महाभागे सम्यक् चीर्णेन केशवम् आत्मना शुद्धभावेन नियतात्मा भजाव्ययम् अयं वै सर्वयज्ञाख्यः सर्वव्रतमिति स्मृतं तपः सारमिदं भद्रे दानं चेश्वरतर्पणं त एव नियमः साक्षात् एव च यमोत्तमाः तपोदानं व्रतं यज्ञो येन तुष्यत्यधोक्षजः तस्मादेतव्रतं भद्रे प्रयता श्रद्धयाचर भगवान् परितुष्टस्ते वरानासु विधास्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे अदितिपयोव्रतकथनं नाम षोडशोऽध्यायः। अथ सप्तदशोऽध्यायः। श्रीशुक उवाच इत्युक्ता सादिति राजन् स्वर्भत्रा कश्यपेन वै अन्वतिष्ठत व्रतमिदं द्वादशाहमतीन्द्रिता चिन्तयन्त्येकया बुद्ध्या महापुरुषमीश्वरम् प्रगृह्येन्द्रियदुष्टास्वान् मनसा बुद्धिसारथिः मनश्चैकाग्रया बुद्ध्या भगवत्यखिलात्मनि वासुदेवे समाधाय चचारः पयोव्रतम् तस्याः प्रादुर्भूतात भगवानादिपुरुषः पीतवासाश्चतुर्बाहुः शङ्खचक्रगदाधरः तं नेत्रगोचरं वीक्ष्य सहसोत्थाय सादरम् न नाम भुवि कायेन दण्डवत्प्रीतिविह्वला सोत्थाय बद्धाञ्जलिरीडितुं स्थिता नोत्सेह आनन्दजलाकुलेक्षणा बभूव तूष्णीं पुलकाकुलाकृतिस्तद्दर्शनात्युत्सवगात्रवेपथुः प्रीत्या सनेर्गद्गदया गिरा हरिं तुष्टावसादेभ्यदितिः कुरुद्वः उद्वीक्षति सा पिबतीव चक्षुषा रमापतिं यज्ञपतिं जगत्पतिम् अदितिरुवाच यज्ञेश यज्ञपुरुषाच्युततीर्थपाद तीर्थश्रवः श्रवणमङ्गलनामधेय आपन्नलोकवृजिनोपशमोदयाद्य षण्णः कृधीश भगवन्नसि दीननाथः विश्वाय विश्वभवनस्थितिसंयमाय स्वैरं गृहीत पुरशक्तिगुणाय भुम्ने स्वस्थाय शश्वदुपबृंहत पूर्णबोध व्यापादितात्तमसहरये नमस्ते आयुः परं वपुरभीष्टमतुल्यलक्ष्मीर्द्यो भूरसः सकलयोगुगुणास्त्रिवर्गः ज्ञानं च केवलमनन्त भवन्ति तुष्टात् त्वत्तो नृणां किमु सपत्न जयादिराशिः। श्रीशुक उवाच आदित्यैवं स्तुतो राजन् भगवान् पुष्करेक्षणः क्षेत्रज्ञः सर्वभूतानाम् इति होवाच भारत। श्रीभगवानुवाच देवमातर भवत्या मे विज्ञातं चिरकाङ्क्षितं
यत्सपत्नेर्हृतक्षीणां च्यापितानां स्वधामतः तान् विनिर्जित्य समरे दुर्मदाना सुरर्षभान् प्रतिलब्धजयश्रीभिः पुत्रैरिच्छशुपाशितो इन्द्रज्येष्ठे स्वतनरेर्हतानां युधि विद्विषां स्त्रियो रुदन्ति रासाद्य द्रष्टुमिच्छसि दुःखिताः आत्मजांसु समृद्धास्त्वं प्रत्यहृतयशः श्रियः नाकपृष्ठमधिष्ठाय क्रीडतो द्रष्टुमिच्छसि प्रायोऽधुना ते सुरयूथनाथ अपारणीया इति देवि मे मतिः यत्तेऽनुकूलेश्वर विप्रगुप्ता न विक्रमस्तत्र सुखं ददाति अथाप्युपायो मम देवि चिन्त्यः सन्तोषितस्य व्रतचर्यया ते ममार्चनन्नार्हति गन्तुमन्यथा श्रद्धानुरूपं फलहेतुकत्वात् त्वयार्चितश्चाहमपत्यगुप्तये पयोव्रतेनानुगुणं समीडितः स्वांशेन पुत्रत्वमुपेत्य ते सुतान् गोप्तास्मि मारीच तपस्यधिष्ठितः उपधावपतिं भद्रे प्रजापतिमकल्मषं मां च भावयति पत्या बिम्बरूपमवस्थितं नैतत्परस्मा आख्येयं पृष्ठयापि कथञ्चन सर्वं सम्पद्यते देवी देवगुह्यं सुसंवृतम् श्रीशुक उवाच एतावदुक्त्वा भगवान् तत्रैवान्तरधीयत अदितिर्दुर्लभं लब्ध्वा हरेर्जन्मात्मनि प्रभो उपाधावत्पतिं भक्त्या परया कृतकृत्यवत् स वै समाधियोगेन कश्यपस्तदबुध्यत प्रविष्टमात्मनि हरे रंशंह्यवितथेक्षणः सोदित्यां वीर्यमाधत्त तपसा चिरसंभृतं समाहितमना राजन् दारुण्यग्निं यथा निलः अदितेर्धिष्ठितिं गर्भं भगवन्तं सनातनं हिरण्यगर्भो विज्ञाय समीडे गुह्यनामभिः ब्रह्मोवाच जयोरुगाय भगवन् उरुक्रमनमोऽस्तु ते नमो ब्रह्मण्यदेवाय त्रिगुणाय नमो नमः नमस्ते कृष्णिगर्भाय वेदगर्भाय वेधसे त्रिनाभाय त्रिपृष्ठाय सिपिविष्टाय विष्णवे त्वमादिरन्तो भुवनस्य मध्यम अनन्तशक्तिं पुरुषं यमाहु कालो भवानाक्षिपतीश विश्वं श्रोतो यथान्तः पतितं गभीरं त्वं वै प्रजानां स्थिरजङ्गमानां प्रजापतीनामसि सम्भविष्णुः दिवौकसां देवदिवश्च्युतानां परायणं नौरिव मज्जतोऽप्सु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टम स्कन्धे वामन प्रादुर्भावे सप्तमोऽध्यायः अथाष्टादशोऽध्यायः श्रीशुक उवाच इत्थं वीरञ्च स्तुतकर्मवीर्यः प्रादुर्बभूवामृतभूरदित्यां चतुर्भुजः शङ्खगदाब्जचक्रः पिशङ्गवास नलिनायते क्षणः श्यामापदातो झसराजकुण्डलत् विशोल्लसच्छ्रीवदनाम्बुजः पुमान् श्रीवत्सवक्षा वलयाङ्गदोल्ल सत्किरीटकाञ्चीगुणचारुनूपुरः मधुव्रतव्रातविघुष्टया स्वया विराजितः श्रीवनमालया हरे प्रजापतेर्वैष्मतमः स्वरोचिषा विनाशयन् कण्ठनिविष्टकौस्तुभः दिशः प्रसेदुः सलिलाशयास्तदा प्रजाः स्प्रहिष्टारितवो गुणान्विताः द्यौरन्तरिक्षक्षितिरग्नजिह्वा गावो द्विजाः सञ्जर्हिषुर्नगाश्च
श्रोणायं श्रवणा द्वादश यं मुहूर्तेऽभिजितिः प्रभो सर्वे नक्षत्रताराद्याश्चक्रुस्तज्जन्म दक्षिणं द्वादश्यां सविता तिष्ठन् मध्यं दिनगतो नृप विजया नाम सा प्रोक्ता यस्यां जन्म विदुर्हरेः शङ्खदुन्दुभयो नेतुर्मृदङ्गपणवानिकाः चित्रवादित्रतूर्याणां निर्घोषस्तुमलोऽभवत् प्रीताश्चापस्सरसो नित्यं गन्धर्वप्रवरा जगुः तुष्टुवुर्मुनयो देवा मनवः पितरोऽग्नयः सिद्धिविद्याधरगणाः सखिं पुरुषकिन्नराः चारणा यक्षरक्षांसे सुपर्णा भुजगोत्तमाः गायन्तोति प्रशंसन्तो नृत्यन्तो विबुधानुगाः आदित्य आश्रमपदं कुसुमैः समवाकिरन् दृष्ट्वादितिस्तं निजगर्भसम्भवं परं पुमांसं मुदपापविस्मिता गृहीतदेहं निजयोगमायया प्रजापतिश्चाह जयेति विस्मितः यत्तत्पपुर्भाति विभूषणायुधैर्व्यक्तच्चिद्व्यक्तमधारयद्धरिः बभूव तेनैव स वामनो वटुः सम्पश्यतोर्दिव्यगतिर्यथा नटः तं वटुं वामनं दृष्ट्वा मोदमानं महर्षयः कर्माणि कारयामासुः पुरस्कृत्य प्रजापतिं तस्योपनीयमानस्य सावित्रीं सवितब्रवीत् बृहस्पतिर्ब्रह्मसूत्रं मेखलां कश्यपो ददात् ददौ कृष्णाजिनं भूमिर्दण्डं सोमो वनस्पतिः कोऽपि नाच्छादनं माता ज्योच्छत्रं जगतः पतेः कमण्डलुं वेदगर्भः कुशान् सप्तर्षयो ददुः अक्षमालं महाराज सरस्वत्यव्ययात्मनः तस्मा इत्युपनीताय यक्षरात् पात्रिकामदात् भिक्षां भगवती साक्षात् उमा दादम्बिका सते स ब्रह्मवर्चसेनेवं सभां सम्भावितो वटुः ब्रह्मर्षिगणसञ्जुष्टाम् अत्यरोचतमारिषः समिद्धमाहितं वह्निं कृत्वा परिसमूहनं परिस्तीर्य समभ्यर्च्य समिद्भिर्जुहोद्विजः श्रुत्वा समेधेर्यजमानमूर्जितं बलिं भृगूणामुपकल्पितैस्ततः जगाम तत्राखिलसारसम्भृतो भारेण गां सन्नमयन् पदे पदे तं नर्मदायास्तट उत्तरे बलिर्यरित्वजस्ते भृगुकच्छ संज्ञके प्रवर्तयन्तो भृगवः क्रतूतमं व्यचक्षतारादुदितं यथा रविं तरित्विजो यजमानः सदस्य हस्तत्विषो वामनचेतसा नृप सूर्यः किलायाच्युतवा विभावसु सनत्कुमारो तद्दृक्षया क्रतुः इत्थं स यिष्येषु भृगुस्वनैकधा वितर्क्यमाणो भगवान् स वामनः छत्रं सदण्डं सजलं कमण्डलुं विवेश बिभ्रद्धयमेधवाटमुं मोञ्जा मेखलया वीतम् उपवीताजिनोत्तरं जटिलं वामनं विप्रं मायामाणवकं हरिं प्रविष्टं वीक्ष्य भृगवः शशिष्यास्ते सहाग्निभिः प्रत्यगृह्णन् समुत्थाय संक्षिप्तास्तस्य तेजसा यजमानः प्रमुदितो दर्शनीयं मनोरमं रूपानुरूपावयवं तस्मा आसनमाहरत् स्वागतेनाभिनन्द्याथ पादो भगवतो बलिः अवनिज्यार्चयामास मुक्तसङ्गमनोरमं तत्पादशौचं जनकल्मषापहं सधर्मविन्मूर्धन यदधात्सु मङ्गलं
यद्देवदेवो गिरिश्चन्द्रमौलिर्दधारमूर्ध्ना परया च भक्त्या। बलिरुवाच स्वागतं ते नमस्तुभ्यं ब्रह्मण किं करवामते। ब्रह्मर्षीणां तपः साक्षान् मन्ये त्वार्यवपुर्धरम्। अद्य नः पितरस्तृप्ता अद्य नः पावितं कुलम्। अद्य स्विष्टः क्रतुरयं यद्भवानगतो गृहान्। अद्याग्नयो मे सुहुता यथा विधि द्विजात्मजत्वच्चरणावने जने। हतान् हसो वार्भिरियं च भूरहो तथा पुनीता तनुभे पदैस्तव। यद्वटो वाञ्छसि तत्प्रतीच्छ मे त्वामर्थिनं विप्रसुतानुतर्कये। गां काञ्चनं गुणवतधाममृष्टं तथान्न पेयमुत वा विप्रकन्यां। ग्रामान् समृद्धांस्तुरगान् गजान् वा रथांस्तथार्हत्तमसम्प्रतिच्छ। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 8 स्कन्धे वामन प्रादुर्भावे बलिवामन संवादे 18 अथैकोनविंशोऽध्यायः। श्रीशुक उवाच इति वैरोचनिर्वाक्यं धर्मयुक्तं ससुनृतं। निशम्य भगवान् प्रीतः प्रतिनन्द्येदमब्रवीत्। श्रीभगवानुवाच वचस्तवैतज्जनदेव सुनृतं कुलोचितं धर्मयुतं यशस्करम्। यस्य प्रमाणं भृगवः साम्परायै पितामहः कुलवृद्धः प्रशान्तः। न हेतस्मिन् कुले कश्चिन् निसत्त्वः कृपणः पुमान्। प्रत्याख्याता प्रतिश्रुत्य यो वा दाता द्विजातये। न सन्ति तीर्थे युधि चार्थिनार्थिताः पराङ्मुखा ये त्वमनस्विनो नृपाः। युष्मत्कुले यद्यशशामलेन प्रह्राद उद्भाति यथोडुपः खे। यतो जातो हिरण्याक्षश्चरन्नेक इमां महीं। प्रतिवीरं दिग्विजये नाविनन्दत गदायुधः। यं विनिर्जित्य कृच्छ्रेण विष्णुः क्षोमोद्धार आगतं। नात्मानं जयिनं मेने तद्वीर्यं भर्यनुस्मरन्। निशम्य तद्ध्वं भ्राता हिरण्यकशिपुः पुरा। हन्तुं भ्रातृहणं क्रुद्धो जगामनिलयं हरेः। तमायान्तं समालोक्य शूलपाणिं कृतान्तवत्। चिन्तयामास कालज्ञ विष्णुर्माया विनाम्बरः। यतो यतोऽहं तत्रासौ मृत्योः प्राणभृतामिव। अतोऽहमस्य हृदयं प्रवेक्ष्यामि पराग्दृशः। एवं स निश्चित्य रिपोः शरीरम् अधावतो निर्विविशे सुरेन्द्र। श्वासानिलान्तर्हितसूक्ष्मदेहस्तत्प्राणरन्ध्रेण विवग्नचेताः। सतन्निकेतं परिमृश्य शून्यम् अपस्मानः कुपितो ननाद। क्षमां द्यां दिशः खं विवरान् समुद्रान् विष्णुं विचन्वं न ददर्श वीरः। अपश्यन्निति होवाच मयान्विष्टमिदं जगत्। भ्रातृहा मे गतो नूनं यतो नावर्तते पुमान्। वैरानुबन्ध एतावान् मृत्योरिहं देहिनाम्। अज्ञानप्रभवो मृत्युर्हमानोपबृंहितः। पित्रा प्रह्लादपुत्रस्ते तद्विद्वान् द्विजवत्सलः। स्वमायुर्द्विजलिङ्गेभ्यो देवेभ्यो दात्सयाचितः। भवानाचरितान् धर्मान् नास्थितो गृहमेधिभिः। ब्राह्मणे पूर्वजे सूरैरन्यैश्चोद्धामकीर्तिभिः। तस्मात् त्वत्तो महीमीषत् वृणेऽहं वरदर्शवात्। पदानि त्रीणि दैत्येन्द्र संमितानि पदा मम। नान्यत्ते कामये राजन् वदान्या जगदीश्वरात्।
नैनः प्राप्नोति वै विद्वान् यावदर्थपतिग्रह बलिरुवाच अहो ब्राह्मणदायात् वाचस्ते वृद्धसम्मताः त्वं बालो बालिशमतिः स्वार्थं प्रत्यबुधो यथा मां वचोभिः समाराध्य लोकानामेकमीश्वरं पदत्रयं वृणीतेय बुद्धिमान् द्विपदाशुषम् न पुमान् मामुपव्रज्य भूयो चातितुमर्हति तस्माद्वित्तिकरीं भूमिं वटो कामं प्रतिच्छ मे। श्रीभगवानुवाच यावन्तो विषयः प्रेष्ठास्त्रिलोक्यामजितेन्द्रियं न शक्नुवन्ति ते सर्वे प्रतिपूरयितुं नृप। त्रिभिः क्रमेण सन्तुष्टो द्वीपेनापि न पूज्यते नववर्षसमेतेन सप्तद्वीपवरेच्छया सप्तद्वीपाधिपतयो निपावेन्यगयादयः अर्थे कामेर्गतानान्तं तृष्णाय इति न श्रुतं यदृच्छयोपपन्नेन सन्तुष्टो वर्तते सुखं नासन्तुष्टस्त्रिभिर्लोकैर्व्रजितात्मोपसादिते पुंसोऽयं संसृतिर्हेतुर्सन्तोषोऽर्थकामयोः यदृच्छयोपपन्नेन सन्तोषो मुक्तये स्मृतः यदृच्छालाभतुष्टस्य तेजो विप्रस्य वर्धते तत्प्रशाम्यत् सन्तोषात् अम्भसेवासु शिक्षिणः तस्मात् त्रीणि पदान्येव व्रीणे त्वद्वर्षदर्शभात् एतावतैव सिद्धोऽहं वित्तं यावत् प्रयोजनम्। श्रीशुक उवाच इत्युक्तः सः सन्नाह वाञ्छातः प्रतिगृह्यताम् वामनाः महिं दातुं जग्राह जलभाजनम् विष्णवेक्ष्मां प्रदास्यन्तम् अशुना असुरेश्वरम् ज्ञानश्चिकीर्षितं विष्णोः शिष्यं प्राह विदाम्बरः। शुक्र उवाच एष वैरोचने साक्षात् भगवान् विष्णुरव्ययः कश्यपाददितिर्जातो देवानां कार्यसाधकः प्रतिश्रुतं त्वयेतस्मै यदनर्थमजानता न साधु मन्ये दैत्यानां महानुपगतो नयः एष ते स्थानमैश्वर्यं श्रियं तेजो यशश्रुतं दास्यत्याच्छिद्य शक्राय मायामाणवको हरिः त्रिभिः क्रमेरिमान् लोकान् विश्वकायः क्रमिष्यति सर्वस्वं विष्णवे दत्त्वा मूढवर्तिष्यसे कथम् क्रमतो गाम्पदैकेन द्वितीयेन दिवं विभोः खं च कायेन महता तार्तीयस्य कुतो गतिः।